सर्वलोकानां विशदे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। स्वागतादिव सम्पृक्तौ वागतत्प्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरौ। चित्रं वरदरोर्मूढे वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तच्छिन्न संशयाः। 7154 7154 17 ಪಂಚಾಂಗ. ಓಂ ಯವೈರ್ಯತಸ್ಮಾದ್ ರುದ್ರಾಘಾತುಕಾಃ ಅನಾಯತನಾ ಹಿ ತಸ್ಮಾದಾಹುಃ ಶಿಥಿಲಂ ವೈ ಮಧ್ಯಮಮಃ ಸ್ತ್ರೀರಾತ್ರಸ್ಯ ವಿಹಿತಧವೈರ್ಯತೇತಿ ತ್ರೈಷ್ಟುಭಂ ಮಧ್ಯಮಮಸ್ಯಾನ್ಹ ಆಜ್ಯಂ ಭವತಿ. ಸಂಯಾನಾನಿ ಸೂಕ್ತಾನಿ ಶಗಂಸತಿ. ಷೋಡಶಿನಗಂ ಶಗಂ ಸತ್ಯನ್ಹೋ ಧೃತ್ಯೈಃ. ಅಶಿಥಿಲಂ ಭಾವಾಯ ತಸ್ಮಾತ್ ಶ್ರೀರಾತ್ರಸ್ಯ ಅಗ್ನಿಷ್ಟೋಮ ಏವ ಪ್ರಥಮಮಃ. ಸ್ಯಾದಥೋಕ್ತ್ಯೋಥಾತಿರಾತ್ರಃ. ಸ್ಯಾದಥೋಕ್ತ್ಯೋಥಾತಿರಾತ್ರಃ. ಇದು ಪ್ರಾಬ್ಲಮ್ ಇರ್ಕಾದ್ಲ. ಹಾಂ ಓ ಸರಿ ಸರಿ. ಸ್ಯಾದಥೋಕ್ತ್ಯೋಥಾತಿರಾತ್ರಃ. ಏಷಾನ್ ಲೋಕಾನಾಂ ವಿಧೃತ್ಯೈ. ತ್ರೀಣಿ ತ್ರೀಣಿ ಶತಾನ್ಯನೋಚೀನಾಹಂ. ಅವ್ಯವಚ್ಛಿನ್ನಾನಿ ದಧಾತಿ. ಏಷಾನ್ ಲೋಕಾನಾಮನುಸಂತತ್ಯೈ.
दशतन्न विच्छिन्द्यात् दशरं न विच्छिद्यात् दशरं न विच्छिद्यात् विराजन्नेद्विच्छिनधानीति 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 अथ या सहस्रतम्यासीत् अदया सहस्रतम्यासीत् अदया सहस्रतम्यासीत् तस्यामिन्द्रश्च विष्णुश्च व्यायच्छेताम् तस्यामिन्द्रश्च विष्णुश्च व्यायच्छेताम् तस्यामिन्द्रश्च विष्णुश्च व्यायच्छेताम् स इन्द्रो मन्यतानया वै स इन्द्रो मन्यतानया वै स इन्द्रो मन्यतानया वै इदं विष्णुः सहस्रं वर्क्ष्यत इति इदं विष्णुः सहस्रं वर्ष्यत इति इदं विष्णुः सहस्रं वर्ष्यत इति तस्याम कल्पेतान् द्विभाग इन्द्रस्तृतीये तस्यामकल्पेतां विभाग इन्द्रस्तृतीये तस्यामकल्पेतां विभाग इन्द्रस्तृतीये विष्णुस्तद्वा एषाभ्यनोच्यते विष्णुस्तद्वा येषाभ्यनुमुच्यते विष्णुस्तद्वा येषाभ्यनुमुच्यते उभाजिज्ञथुरिति तां वा एताम् उपाजिज्ञथुरिति तां वा एताम् उपाजिज्ञथुरिति तां वा एताम् अच्छावाक एव शगं सत्यथया सहस्रतमी अच्छा भाग एव शकुं सत्यथया सहस्रतमी अच्छा भाग एव शकुं सत्यथया सहस्रतमी साहोत्रे देयेति होतारं वा अभ्यतिरिच्यते राहो देयेति होतारं वा अभ्यतिरिच्यते साहो देयेति होतारं वा अभ्यतिरिच्यते यदतिरिच्यते होताना आप्तस्य यदतिरिच्यते होतानाप्तस्य यदतिरिच्यते होतानाप्तस्य आपयिताथाहुरुन्नेत्रे देयेति अपयिताहुरुन्नेत्रे देयेति अपयिताहुरुन्नेत्रे देयेति अतिरिक्ता वा एषा सहस्रस्यातिरिक्तः अतिरिक्ता वा एषा सहस्रस्यातिरिक्तः अतिरिक्ता वा एषा सहस्रस्यातिरिक्तः पुण्येतर्त्विजामथाहुः सर्वेभ्यः सदस्येभ्यो देयेत्यथाहुः सदस्येभ्यो देयेत्यथाहुः सदस्येभ्यो देयेत्यथाहुः उदाकृत्या सावशञ्चरेदिति उदाकृत्या सावशञ्चरेदिति उदाकृत्या
उदाहृत्यासावशं चरेदिति उदाहृत्यासावशं चरेदिति अथाहुर्ब्रह्मणे चाग्निधे च देयेति अथाहुर्ब्रह्मणे चाग्निधे च देयेति अथाहुर्ब्रह्मणे चाग्निधे च देयेति द्विभागं ब्रह्मणे तृतीयमग्निधे विभागं ब्रह्मणे तृतीयमग्निधे विभागं ब्रह्मणे तृतीयमग्निधे ऐन्द्रो वै ब्रह्मा वैष्णवोऽग्नीत् ऐन्द्रो वै ब्रह्मा वैष्णवोऽग्नीत् ऐन्द्रो वै ब्रह्मा वैष्णवोऽग्नीत् यथैव तावकल्पेतामित्यथाहुः यथैव तावकल्पेतामित्यथाहुः यथैव तावकल्पेतामित्यथाहुः या कल्याणी बहुरूपा सा देयेति या कल्याणी बहुरूपा सा देयेति या कल्याणी बहुरूपा सा देयेति अथाहुर्या द्विरूपो भयत एनी सा देयेति अथाहुर्या द्विरूपो भयत एनी सा देयेति अथाहुर्या द्विरूपो भयत एनी सा देयेति सहस्रस्य परिगृहीत्यैतद्वै सहस्रस्य परिगृहीत्यैतद्वै सहस्रस्य परिगृहीत्यैतद्वै एतत्सहस्रस्यायनगं सहस्रम् एतत्सहस्रस्यायनगं सहस्रम् एतत्सहस्रस्यायनगं सहस्रम् स्तोत्रिया सहस्रं दक्षिणा सहस्रसंमितः स्तोत्रिया सहस्रं दक्षिणा सहस्रसंहिता स्तोत्रिया सहस्रं दक्षिणा सहस्रसंहिता सुवर्गो लोकः सुवर्गस्य लोकस्याभिजित्यै सुवर्गो लोकः सुवर्गस्य लोकस्याभिजित्यै सुवर्गो लोकः सुवर्गस्य लोकस्याभिजित्यै अब्रवीच्च तदन्तरिक्षं ददाति अब्रवीच्च तदन्तरिक्षं ददाति अब्रवीच्च तदन्तरिक्षं ददाति अच्छावाकश्च देयेति सप्तचत्वारिंशच्च अच्छावाकश्च देयेति सप्तचत्वारिंशच्च अच्छावाकश्च देयेति सप्तचत्वारिंशच्च सोमो वै सहस्रमविन्दत् सोमो वै सहस्रमविन्दत् सोमो वै सहस्रमविन्दत् तमिन्द्रोऽन्वविन्दत्तौ यमोऽन्यागच्छत् तमिन्द्रोऽन्वविन्दत्तौ यमोऽन्यागच्छत् तमिन्द्रोऽन्वविन्दत्तौ यमोऽन्यागच्छत् तावब्रवीदस्तु मेत्रापीति तावब्रवीदस्तु मेत्रापीति तावब्रवीदस्तु मेत्रापीति अस्तु हि इत्यब्रूताम् अस्तु हि इत्यब्रूताम् अस्तु हि इत्यब्रूताम् स यम
यम एकस्यां वीर्यं पर्यपश्यत् संयमैकस्यां वीर्यं पर्यपश्यत् संयमैकस्यां वीर्यं पर्यपश्यत् इयं वा अस्य सहस्रस्य वीर्यं बिभर्तीति इयं वा अस्य सहस्रस्य वीर्यं बिभर्तीति इयं वा अस्य सहस्रस्य वीर्यं बिभर्तीति तावब्रवीदियं ममास्त्वेतत् तावब्रवीदियं ममास्त्वेतत् तावब्रवीदियं ममास्त्वेतत् युवयोरिति तावब्रूतागं सर्वे वै युवयोरिति तावब्रूतागं सर्वे वै युवयोरिति तावब्रूतागं सर्वे वै एतदेतस्यां वीर्यं परिपश्यामः एतदेतस्यां वीर्यं परिपश्यामः एतदेतस्यां वीर्यं परिपश्यामः अगं क्षमाहरामः इति अगं क्षमाहरामः इति अगं क्षमाहरामः इति तस्यामगं क्षमाहरन्ततामप्सु प्रावेशयन् तस्यामगं क्षमाहरन्ततामप्सु प्रावेशयन् तस्यामगं क्षमाहरन्ततामप्सु प्रावेशयन् सोमायो देहीति सारोहिणी सोमायो देहीति सारोहिणी सोमायो देहीति सारोहिणी पिङ्गलैकहायनी रूपं कृत्वा पिङ्गलैकहायनी रूपं कृत्वा पिङ्गलैकहायनी रूपं कृत्वा त्रयस्त्रिगं शता च त्रिभिश्च त्रयस्त्रिगं शता च त्रिभिश्च त्रयस्त्रिगं शता च त्रिभिश्च शतैः सहोदैस्तस्माद्रोहिण्या शतैः सहोदैस्तस्माद्रोहिण्या शतैः सहोदैस्तस्माद्रोहिण्या पिङ्गलयैकहायन्या सोमं क्रीणीयात् पिङ्गलयैकहायन्या सोमं क्रीणीयात् पिङ्गलयैकहायन्या सोमं क्रीणीयात् य एव विद्वान् रोहिण्या य एवं विद्वान् रोहिण्या य एवं विद्वान् रोहिण्या पिङ्गलयैकहायन्या सोमं क्रीणाति पिङ्गलयैकहायन्या सोमं क्रीणाति पिङ्गलयैकहायन्या सोमं क्रीणाति त्रयस्त्रिगं शता चैवास्य त्रिभिश्च त्रयस्त्रिगं शता चैवास्य त्रिभिश्च त्रयस्त्रिगं शता चैवास्य त्रिभिश्च शतैः सोमः क्रीतो भवति शतैः सोमः क्रीतो भवति शतैः सोमः क्रीतो भवति सुक्रीतेन यजते तामप्सु प्रावेशयन् सुक्रीतेन यजते तामप्सु प्रावेशयन् सुक्रीतेन यजते तामप्सु प्रावेशयन् इन्द्रायो देहीति सारोहिणी लक्ष्मणा इन्द्रायो देहीति सारोहिणी लक्ष्मणा
इन्द्रायो देहीति सारोहिणी लक्ष्मणा पष्टौ हि वार्त्रघ्निरूपं कृत्वा अष्टौ जीवाग्निरूपं कृत्वा अष्टौ जीवाग्निरूपं कृत्वा त्रयस्त्रिगं शता च त्रिभिश्च त्रयस्त्रिविंशताचत्रिभिश्च शतैः सहोदैस्तस्माद्रोहिणीम् शतैः सहोदैस्तस्माद्रोहिणी लक्ष्मणां पष्टौ हीं वार्त्रघ्नीं दद्यात् य एवं विद्वान् रोहिणीं लक्ष्मणाम् विद्वान् रोहिणी लक्ष्मणा पष्टौ हीं वार्त्रघ्नीं ददाति त्रयस्त्रिगं षच्चैवास्य त्रीणि च शतानि सा दत्ता भवति तामप्सु प्रावेशयन् यमायो देहीति सा जरति मूर्खा तज्जघन्यारूपं कृत्वा त्रयस्त्रिगं शता च त्रिभिश्च शतैः सहोदैत् तस्माज्जरति मूर्खाम् तज्जघन्यामनुस्तरणीं कुर्वीत य एवं विद्वान् जरति मूर्खान् तज्जघन्यामनुस्तरणीं कुरुते त्रयस्त्रिगं षच्चैवास्य त्रीणि च शतानि यामुष्मिल्लोके भवति वागेव सहस्रतमी तस्मात् वरो देयः सा हि वरः
सहस्रमस्य सा दत्ता भवति सहस्रमस्य सा दत्ता भवति सहस्रमस्य सा दत्ता भवति तस्माद्वरो न प्रतिगृह्यः तस्माद्वरो न प्रतिगृह्यः तस्माद्वरो न प्रतिगृह्यः सा हि वरः सहस्रमस्य प्रतिगृहीतं भवति सा हि वरः सहस्रमस्य प्रतिगृहीतं भवति सा हि वरः सहस्रमस्य प्रतिगृहीतं भवति इयं वर इति ब्रूयादथान्यां ब्रूयात् इयं वर इति ब्रूयादथान्यां ब्रूयात् इयं वर इति ब्रूयादथान्यां ब्रूयात् इयं ममेति तथा आस्य तत्सहस्रम् इयं ममेति तथा आस्य तत्सहस्रम् इयं ममेति तथा आस्य तत्सहस्रम् अप्रतिगृहीतं भवत्युभयत एनी स्यात् अप्रतिगृहीतं भवत्युभयत एनी स्यात् अप्रतिगृहीतं भवत्युभयत एनी स्यात् तदाहुरन्यत एनी स्यात् तदाहुरन्यत एनी स्यात् तदाहुरन्यत एनी स्यात् सहस्रं परस्तादेतमिति सहस्रं परस्तादेतमिति सहस्रं परस्तादेतमिति यैव वरः कल्याणी रूपसमृद्धा यैव वरः कल्याणी रूपसमृद्धा यैव वरः कल्याणी रूपसमृद्धा सा स्यात् सा हि वरः समृद्ध्यै सा स्यात् सा हि वरः समृद्ध्यै सा स्यात् सा हि वरः समृद्ध्यै तामुत्तरेणाग्नेऽध्रं पर्याणीय तामुत्तरेणाग्नेऽध्रं पर्याणीय तामुत्तरेणाग्नेऽध्रं पर्याणीय आहवनीयस्यान्ते द्रोणकलशमवघ्रापयेत् आहवनीयस्यान्ते द्रोणकलशमवघ्रापयेत् आहवनीयस्यान्ते द्रोणकलशमवघ्रापयेत् आजिघ्रकलशं मह्युरुधारा आजिघ्रकलशं मह्युरुधारा आजिघ्रकलशं मह्युरुधारा पयस्वत्या त्वा विशन्त्विन्दवः पयस्वत्या त्वा विशन्त्विन्दवः पयस्वत्या त्वा विशन्त्विन्दवः समुद्रमिव सिन्धवः सामा सहस्र आभज समुद्रमिव सिन्धवः सामा सहस्रः समुद्रमिव सिन्धवः सामा सहस्रः समुद्रमिव सिन्धवः सामा सहस्र आभज समुद्रमिव सिन्धवः सामा सहस्र आभज समुद्रमिव सिन्धवः सामा सहस्र आभज प्रजया पशुभिः सह पुनर्मा विशतात् प्रजया पशुभिः सह पुनर्मा विशतात् प्रजया पशुभिः सह पुनर्मा विशतात् त्रयिरिति
प्रजयैवैनं पशुभिरय्या समर्थयति प्रजावान् पशुमान् रयिमान् भवति य एवं वेद तया सहाग्निध्रम् परेत्य पुरस्तात् प्रतीच्यां तिष्ठन्त्याम् जुहुयादुभाजिज्ञथुर्न पराजयेथे न पराजिज्ञे कतरश्च नैनो इन्द्रश्च विष्णो यदपस्पृधेथाम् त्रेधा सहस्रं वितदैरयेथामिति त्रेधा विभक्तं वै त्रिरात्रे सहस्रगं साहस्रीमेवैनां करोति सहस्रस्यैवैनां मात्रां करोति रूपाणि जुहोति रूपैरेवैनागं समर्थयति तस्या उपोत्थाय कर्णमाजपेत् इडेरन्ते दिते सरस्वती प्रिये प्रेयसि महि विश्रुत्येतानि ते अग्निये नामानि सुकृतम् मा देवेषु ब्रूतादिति देवेभ्यः एवैनमा वेदयत्यन्वेनं देवा बुध्यन्ते
एवैनमावेदयत्यभिप्रेणं देवा बुध्यन्ते एवैनमावेदयत्यन्वेनं देवा बुध्यन्ते एतदेतस्यां वीर्यमस्य त्रिभिश्च दत्ता सहस्रतमी एतदेतस्याः बीजमस्य त्रिभिश्च दत्ता सहस्रतमी एतदेतस्याः बीजमस्य त्रिभिश्च दत्ता सहस्रतमी तस्मादेव वरः सम्मात्रामेकान्न चत्वारिपुंशच्च तस्मादेव वरः सम्मात्रामेकान्न चत्वारिपुंशच्च तस्मादेव वरः सम्मात्रामेकान्न चत्वारिपुंशच्च सहस्रतम्या वै यजमानः सुवर्गं लोकमेति सहस्रतम्या वै यजमानः सुवर्गं लोकमेति सहस्रतम्या वै यजमानः सुवर्गं लोकमेति सैनकं सुवर्गं लोकं गमयति सैनकं सुवर्गं लोकं गमयति सैनकं सुवर्गं लोकं गमयति सामा सुवर्गं लोकं गमयेत्याह सामा सुवर्गं लोकं गमयेत्याह सामा सुवर्गं लोकं गमयेत्याह सुवर्गमेवैनं लोकं गमयति स्वर्गमेवैनं लोकं गमयति सुवर्गमेवैनं लोकं गमयति सामा ज्योतिष्मन्तं लोकं गमयेत्याह सामा ज्योतिष्मन्तं लोकं गमयेत्याह सामा ज्योतिष्मन्तं लोकं गमयेत्याह सुवर्गमेवैनं लोकं गमयति ज्योतिष्मन्तमेवैनं लोकं गमयति ज्योतिष्मन्तमेवैनं लोकं गमयति सामा सर्वान् पुण्यान् लोकान् गमयेत्याह सामा सर्वान् पुण्यान् लोकान् गमयेत्याह सामा सर्वान् पुण्यान् लोकान् गमयेत्याह सर्वानेवैनं पुण्यान् लोकान् गमयति सर्वानेवैनं पुण्यान् लोकान् गमयति सर्वानेवैनं पुण्यान् लोकान् गमयति सामा प्रतिष्ठां गमय प्रजया पशुभिः सामा प्रतिष्ठां गमय प्रजया पशुभिः सामा प्रतिष्ठां गमय प्रजया पशुभिः सह पुनर्मा विशताद्रयिरिति प्रजयैवैनं पशुभिरय्यां प्रतिष्ठापयति इवैनं पशुभिरय्यां प्रतिष्ठापयति प्रजयैवैनं पशुभिरय्यां प्रतिष्ठापयति प्रजावान् पशुमान् रयिमान् भवति प्रजावान् पशुमान् रयिमान् भवति प्रजावान् पशुमान् रयिमान् भवति य एवं वेद तामग्निदेवा ब्रह्मणे वा य एवं वेद तामग्निदेवा ब्रह्मणे वा य एवं वेद तामग्निदेवा ब्रह्मणे वा होत्रे वोद्गात्रे वा आध्वर्यवे वा दद्यात् होत्रे वोन्धात्रे वा आध्वर्यवे वा दद्यात् होत्रे वोन्धात्रे वा आध्वर्यवे वा दद्यात्
सहस्रमस्य सा दत्ता भवति सहस्रमस्य सा दत्ता भवति सहस्रमस्य सा दत्ता भवति सहस्रमस्य प्रतिगृहीतं भवति सहस्रमस्य प्रतिगृहीतं भवति सहस्रमस्य प्रतिगृहीतं भवति यस्तामविद्वान् प्रतिगृह्णाति यस्तामविद्वान् प्रतिगृह्णाति यस्तामविद्वान् प्रतिगृह्णाति तां प्रतिगृह्णीयादेकासी तां प्रतिगृह्णीयादेकासी तां प्रतिगृह्णीयादेकासी न सहस्रमेकान्त्वा भूतां प्रतिगृह्णामि न सहस्रमेकां वा भूतां प्रतिगृह्णामि न सहस्रमेकां वा भूतां प्रतिगृह्णामि न सहस्रं य एवं वेद न सहस्रमेकामा भूता विषमा न सहस्रमेकामा भूता विषमा न सहस्रमेकामा भूता विषमा सहस्रमित्येकामेवैनां भूतां प्रतिगृह्णाति सहस्रमित्येकामेवैनां भूतां प्रतिगृह्णाति सहस्रमित्येकामेवैनाति न सहस्रं य एवं वेद न सहस्रं य एवं वेद न सहस्रं य एवं वेद स्योनासि सुषदा सुषेवा स्योनासि सुषदा सुषेवा स्योनासि सुषदा सुषेवा स्योनामाविश सुषदामाविश स्योनामाविश सुषदामाविश स्योनामाविश सुषदामाविश सुषेवामाभिषेत्याह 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 स्योनैवैनगं सुषदा सुषेवा भूता विशति स्योनैवैनगं सुषदा सुषेवा भूता विशति स्योनैवैनगं सुषदा सुषेवा भूता विशति नैनगं हिनस्ति ब्रह्मवादिनो वदन्ति नैनगं हिनस्ति ब्रह्मवादिनो वदन्ति नैनगं हिनस्ति ब्रह्मवादिनो वदन्ति सहस्रगं सहस्रतं यन्वेति सहस्रगं सहस्रतं यन्वेति सहस्रगं सहस्रतं यन्वेति सहस्रतमेकं सहस्रामिति सहस्रतमेकं सहस्रामिति सहस्रतमेकं सहस्रामिति यत्प्राचीमुत्सृजेत् यत्प्राचीमुत्सृजेत् सहस्रगं सहस्रतं यन्वियात् सहस्रगं सहस्रतं यन्वियात् सहस्रगं सहस्रतं यन्वियात् य तत्सहस्रमप्रज्ञात्रगं सुभर्गं लोकम् तत्सहस्रमप्रज्ञात्रगं सुवर्गं लोकम् तत्सहस्रमप्रज्ञात्रगं सुवर्गं लोकम् न
प्रजानीयात् प्रतीचिमुत्सृजति न प्रजानीयात् प्रतीचिमुत्सृजति न प्रजानीयात् प्रतीचिमुत्सृजति दागं सहस्रमनुपर्यावर्तते तागुं सहस्रमनुपर्यावर्तते तागुं सहस्रमनुपर्यावर्तते सा प्रजानति सुवर्गं लोकमेति सा प्रजानति सुवर्गं लोकमेति सा प्रजानति सुवर्गं लोकमेति यजमानमभ्युत्सृजति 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 क्षिप्रे सहस्रं प्रजायते क्षिप्रे सहस्रं प्रजायते क्षिप्रे सहस्रं प्रजायते उत्तमानीयते प्रथमा देवान् गच्छति उत्तमानीयते प्रथमा देवान् गच्छति उत्तमानीयते प्रथमा देवान् गच्छति लोकान् गमयति सा विद्वान् लोकान् गमयति सा विद्वान् लोकान् गमयति सा विद्वान् सुषेवामाविषयजमानं द्वादश च सुषेवामाविषयजमानं द्वादश च सुषेवामाविषयजमानं द्वादश च अत्रिरदधादौर्वाय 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 हरिः ॐ अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य